अच्युतम् केशवम् रामनारायणम् कृष्ण दामोदरम् वासुदेवम् हरिम् श्रीधरम् माधवम् गोपिका जानकीनायकम् रामचन्द्रम् भजे अच्युतम् केशवम् सत्यभा माधवम् माधवम् श्रीधरम् राधिकाराधितम् इन्दिरामन्दिरम् चेतसा सुन्दरम् देवकीनन्दनम् मन्दजम् सन्दरे विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणि रागिणे जानके जानये वल्लवे वल्लभायाश्चिदायात्मने कंसविध्वंसिने वंसिने ते नमः कृष्णगोविन्द हे रामनारायण श्रीपदेवासुदेवादितः श्रीनिधे अच्युदानन्दहेवाधवाधोऽक्षध द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सितया शोभितो दण्डकारण्यभू पुण्यता कारणम् लक्ष्मणेन्वानितो वानरैः सेवितोऽगस्त्य सम्पूजितो राघवः पातु मा कुञ्चितः कुन्तलैर्भाजमानाननम् रत्नमो लिम्लसत् कुण्डलम् दण्डयोः हारकेयोरकम् कङ्कन प्रोज्वलम् किञ्चिनी मञ्जुलम् श्यामलम् तम् भजे